ओम श्री गुरुभ्यो नमः। ओम श्री दुर्गायै नमः। अथ दुर्गा सप्तशती प्रथमोऽध्यायः। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नंदा शक्तिः, रक्तदंतिका बीजम्, अग्निस्तत्वं, ऋग्वेदस्वरूपं। श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। अदध्यानम्। ओम खड्गं चक्रगदेषु चापपरिघाञ्छूलं भुशुण्डीं शिरः, शङ्खं सन्ददधीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां, नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां, यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुङ्गैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच। सावर्णिसूर्यतनयो यो मनुः कथ्यतेष्टमः, निशामय तदुत्पत्तिं विस्तरात् गततो मम। महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः, सावर्णिस्तनयो रवेः। स्वारोचिषेन्दरे पूर्वं चैत्रवंशसमुद्भवः, सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले। तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान्, बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तदा। तस्य तैरभवद्युद्धम् अतिप्रबलदण्डिनः, न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः। तदा स्वपुरमायातो निजदेशाधिपोऽभवत्, आक्रान्तः स महाभागः तैस्तदा प्रबलारिभिः। अमात्यैर्बलिभिर्दुष्टैः दुर्बलस्य दुरात्मभिः, कोशो बलं चापहृतं तत्रापि स्वपुरे ततः। ततो मृगया व्याजेन हृदस्वाम्यः स भूपतिः, एकाकी हयमारुह्य जगाम गहनं वनम्। स तत्राश्रममद्राक्षीत् द्विजवर्यस्य मेधसः, प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितम्। तस्थौ कञ्चित् सकालञ्च मुनिना तेन सत्कृतः, इदश्चेदश्च विचरन् तस्मिन् मुनिवराश्रमे। सोचिन्तयत् तदा तत्र मम त्वाकृष्टचेतनः, मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत्। मद्भृत्यैस्तैरसद्वृत्तैः धर्मतः पाल्यते न वा, न जाने सप्रधानो मे शूरहस्ती सदा मदः। मम वैरिवशं यादः कान् भोगान् उपलप्स्यते, ये ममानुगता नित्यं प्रसादधनभोजनैः। अनुवृत्तिं ध्रुवन्तेऽद्य कुर्वन्त्यन्यमहीभृताम्, असम्यग् व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययम्। सञ्जितस्सोऽतिदुःखेन क्षयं कोशो गमिष्यति, एतच्चान्यच्च सततं चिन्तयामास पार्थिवः। तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः, सपृष्टस्तेन कस्त्वं भो हेतुचागमनेऽत्र कः। सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे, इत्याकर्ण्यवजस्तस्य भूपते प्रणयोदितं
प्रत्युवाच सदं वैश्यः प्रश्रयावनतो नृपं। वैश्य उवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनाङ्कुले पुत्रदारेर्निरस्तश्च धनलोभात् साधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहन्न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किन्नु तेषां गृहे क्षेमम् अक्षेमं किन्नु साम्प्रतं कथन्ते किन्नु सद्वृत्ता दुर्वृत्ता किन्नु मे सुताः। राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवदस्नेहम् अनुबध्नाति मानसम्। वैश्य उवाच एवमेतद्यथा प्राह भवान् अस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरता मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पदि स्वजनहार्दञ्च हार्दितेष्वेव मे मनः। किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यञ्च जायते करोमि किं यन्न मनः तेष्वप्रीतिषु निष्ठुरम्। मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा दुदौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथा काश्चित् चक्रतुर्वैश्यपार्थिवौ। राजोवाच भगवंस्त्वामहं प्रष्टुम् इच्छाम्येहं वदस्व तत् दुःखाय यन्मे मनसः स्वच्चित्ताय तदां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वहिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निगृतपुत्रैः दारैर्भृत्यैस्तथोज्जितः स्वजनेन च सन्त्यक्तः तेषु हार्दी तथाप्यते एवमेष तदाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग यादि चैवं पृथक् पृथक् दिवान्ता प्राणिनः केचित् रात्रावन्धा तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किन्तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानञ्च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत् तथोभयोः ज्ञानेऽपि यदि पश्येतान् पतङ्गाञ्छावचञ्जुषु कणमोक्षादृतान् मोहात् पीड्यमानानभिक्षुधा मानुषामनुजव्याघ्र साभिलाषा सुतान् प्रति लोभात् प्रत्युपकाराय नन्मेतान् किन्न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः
महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादागृह्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेः हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किन्द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर ऋषिरुवाच नित्यैव सा जगन्मूर्तिः तया सर्वमिदं तदं तथापि तत्समुत्पत्तिः बहुधा श्रूयता मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुः जगत्येकार्णवीकृते आस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वौ असुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तौ असुरौ चोग्रौ प्रसुप्तं जनार्दनम् तुष्टावयोगनिद्रां ताम् एकाग्रहृदयस्थितः विबोधनार्थाय हरेः हरिनेत्रकृतालयाम् विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोः अतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपां ते जगदोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीः त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टिः त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुषुण्डी परिगायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वतिसुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पात्यत्ति यो जगत्
सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुशरीरग्रहणम् अहमीशान एव च कारिदास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैः उदारैर्देवि संस्तुता मोहयैतौ दुरादर्शौ असुरौ मधुकैटभौ प्रबोधञ्च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेधौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथः तया मुक्तो जनार्दनः एकार्णवेः शयनात् ततः स ददृशे च तौ मधुकैटभौ दुरात्मानौ अधिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्त्वं ब्रह्माणं जनितोद्यमौ समुत्थाय तदस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तौ अपि तावप्यतिबलोन्मत्तौ महामायाविमोहितौ उक्तवन्तौ वरोऽस्मत्तो व्रियतामिति केशवम् श्रीभगवानुवाच भवेदामद्य मे तुष्टौ मम वद्यावुभावपि किमन्येन वरेणात्र एतावद्धि वृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगद विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहिन यत्रोर्वि सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूय शृणु वदामि ते ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। श्रीदुर्गार्पणमस्तु। ॐ